श्री लक्ष्मी नारायण कवचम् श्री भैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचम् मन्त्रगर्भम् च वज्रपञ्जरकाख्यया। श्री वज्रपञ्जरम् नाम कवचम् परमाद्भुतम् रहस्यम् सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोक पितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टोपछन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः। विनियोगः ओम अस्य श्री लक्ष्मी नारायण कवचस्य शिवः ऋषिः त्रिष्टोपछन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ओम कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ओम वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मी कंठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ओम लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः ॐ अं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्ठरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ओम ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लंशः पादौ सदा पातु मूलं लक्ष्मी सहस्त्रपात् ङं यं णं नं मं मे पातु लक्ष्मी सहसकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमो व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्ति दण्ड खड्ग पाशयष्टिध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीषाः पारमार्थदाः अनन्तः पार्थदो नित्य मूर्ध्वे ब्रह्मावताच्च माम् दश दिक्षु सदा पातु
लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः संकर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः श्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हासहौ हः सहौ वहनेर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधम् लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतां ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सार्चयाङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यम् तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यम् कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायण प्रियं वज्रपञ्जरकं वरम गोपनीयं स्वयोनिवत् श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनेदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षुभयं तदीक्ष्यते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर जन्तुः पुनः कोऽर्हति गन्तुमीरितो यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतो दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः
चरन्त्यलोकव्रतमव्रणं वने होतात्मभूताः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्स्योभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय श्वांसेन सर्वत्तनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहीवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यमधर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलम् गायन्त आनन्द समुद्रमग्नाः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलग्व्या च कलया कृताः यथार्चिसोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिरमनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्याम् इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावर्णस्य मोक्षम् सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदयोगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमानाः नैते यदोपसस्रपुरनिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत्
तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजः सहसस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्त चक्रम् उत्सिप्य साम्बुजकरं गिरमाह कृच्छान् नारायणाखिल गुरो भगवन् नमस्ते तमवीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमो मुच दुस्त्रियाणाम् श्रीनारायण कवच ॐ हरिर्विदध्यान् मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापम् पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्पपथ्या द्वन्द्वाद्भयादृशवो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तान् बलो गणात् क्रोधवशादिहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः केशवो गदया प्रातरव्या गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तम् दन्दग्ध्यदन्दग्ध्यरिषैण्यमाशु कक्ष्यं यथावात सखो हुतासः गदेश निस्पर्श निविस्फुलिङ्गे निस्पिण्डि निस्पिण्ड्यजित प्रियासे कूष्माण्डवेनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमत प्रेतमात्रीन् पिशाच विप्रग्रह घोर दृष्टिं दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्दि छिन्दि चक्षुषि चरमं छदचन्द्रछादै दुषामघोनां हरपाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्योगेन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया
तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः आत् सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्त तेजा भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यञ्जसा येन दंशितो स्वरयूतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्य व्याघ्रादिभ्यश्च करिहिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरिविमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रेभिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः शविमानो यवाक्षिराः सवारखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्कृतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टोपछन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः विनियोगः ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवः ऋषिः त्रिष्टोपछन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसहो नेत्रोवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्देकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसहो लक्ष्मी नृसिंहकः ॐ अं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्ठरस्रवः
कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नम् लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमो व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्ति दण्ड खड्ग पाशयष्टिध्वजाङ्किताः शशूला सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्य मूर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर् मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादो नरसिंहकः संकर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः श्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हासहौ हः सहौ वहनेर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतां ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिख्येद्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयत् धारयेद्गुटिका मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सार्चयाङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यम् तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यम् कुचेलाय दुरात्मने
दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायण प्रियं वज्रपञ्जरकं वरम गोपनीयं स्वयोनिवत्। श्री गजेन्द्र मोक्ष स्तोत्रम्। श्री शुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ओं नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनेदं निजमाययार्पितं क्वचिद्विभातं क्व च तत्तिरोहितम् अविद्ददृक्साक्षुभयं तदीक्ष्यते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतो दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने होतात्मभूताः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्स्योभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय श्वांसेन सर्वत्तनुभृन्मनसि प्रतीतं प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यमधर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलग्व्या च कलया कृताः
यथार्चिसोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेणाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्याम् इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावर्णस्य मोक्षम् सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदयोगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमानाः नैते यदोपसस्रपुरनिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजः सहसस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम् उत्सिप्य साम्बुजकरं गिरमाह कृच्छान् नारायणाखिल गुरो भगवन्नमस्ते तमवीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम् श्रीनारायण कवचम् ॐ हरिर्विदध्यान् मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापम् पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थले सुमाया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा दयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृशवो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तान् बलो गणात् क्रोधवशादिहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः केशवो गदया प्रातरव्या गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः
दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धि ऋषैन्यमाशु कक्ष्यं यथा वात सखो हुतासः गदेश निस्पर्श निविस्फुलिंगे निस्पिंडि निस्पिंडजित प्रियासे कूष्माण्डवैनायक यक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रीं पिशाच विप्रग्रह घोर दृष्टिं दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चरमं छद चन्द्रछादे दुषामघोनां हरपाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्योगेन श्रेयः प्रतीपकाः गरुडो भगवानस्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पात सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजा भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यञ्जसायेन दंशितो स्वरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च करिहिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः शविमानो यवाक्षिराः सवारखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधार्यति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्यामृधेश्वरान् अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टोपछन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्ग सिद्ध्यर्थं विनियोग इति स्मृतः विनियोगः ओम
अस्य श्रीलक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टोपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसः नेत्रोऽवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्देकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ अं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्ठरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्त्रपात्। ङं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां। वरुणः पश्चिमो व्यान्मां वायव्येवतु मां मरुत। उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। शशूला सर्वदा पान्तु दिगीषाः पारमार्थदाः। अनन्तः पार्थदो नित्य मूर्ध्वे ब्रह्मावताच्च माम्। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादो नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्युते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः श्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हासहौ हहसहौ वह्निर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधम् लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं
मंत्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां 10 वारं पठेद्रात्रौ रतां ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिख्ये द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सवर्णेनाथ वेष्टयत् धारयेद्गुटिका मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सार्चयाङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचेन पदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायण प्रियं वज्रपञ्जरकं वरम गोपनीयं स्वयोनिवत्। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनेदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षुभयं तदीक्ष्यते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर जन्तुः पुनः कोऽर्हति गन्तुमीरितो यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतो दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने होतात्मभूताः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय
सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदूष्मपाय तत्स्यो भविस्फूर्जितमानसाय नैष्कर्म्य भावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय श्वांसेन सर्वत्तनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यमधर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलव्याचकलया कृताः यथार्चिसोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्याम् इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावर्णस्य मोक्षम् सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमानाः नैते यदोपसस्रपुरनिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजः सहसस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम् उत्सिप्य साम्बुजकरं गिरमाह कृच्छान् नारायणाखिल गुरो भगवन्नमस्ते तमवीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमो मुचदुस्त्रियाणां श्रीनारायण कवचम् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापं पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽज्ञात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयोथ पारिः
विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा दयशीर्षा मां पथि देवकेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृशवो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तान् बलो गणात् क्रोधवशादिहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः केशवो गदया प्रातरव्या गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्ध्यदन्दग्ध्यरिषैन्यमाशु कक्ष्यं यथावात सखो हुतासः गदेश निस्पर्श निविस्फुलिङ्गे निस्पिण्डि निस्पिण्ड्यजित प्रियासे कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रीं पिशाच विप्रग्रह घोर दृष्टिं दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चरमं छद चन्द्रछादे दुषामघोनां हरपाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्योगेन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षद्भूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजा भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यञ्जसा येन दंशितो स्वरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च करिहिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः शविमानो यवाक्षिराः सवारखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि
मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्कृतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान्